राजं ब्रह्मणां ब्रह्मणस्पतः ओम श्री महागणपतये नमः। ओम अच्छे श्री रुद्राध्याय प्रश्न महामंत्रस्य अघोर ऋषिः अनिष्टुप्छन्दः संकर्षमूर्ति स्वरूपो सोमादित्य परम पुरुष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्री सामसदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दशपूर्णमासात्मने गणपतिभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः त्रिपुरुषपदात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकर्मात्मने करसलकरवृन्दाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दशपूर्णमासात्मने हृदये स्वाहा चातुर्मास्यात्मने शिखायै वटे त्रिपुरुषपदात्मने कवचाय ओम ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषणे सर्वकर्मात्मने हस्ताय वटे पूर्वस्वरोमिति निबन्धः ध्यानम् आपातालनवस्तलान्त्रभुवन ब्रह्माण्डमाविस्मरते ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णे द्वान्तामृतैः अस्तोकामृतमेकमीशमनिशं रुद्राद्वाकाञ्चपन् यस्य दरिद्रे धरधरकलशं लिङ्गमाकाशमूर्तिं नक्षत्रं पुष्पमाल्यं ग्रहणकुसुमं चन्द्रवक्न्यर्कनेत्रं कुक्षिसप्तसमुद्रं भुजगिरिशिखरं सप्तपादालपाकं वेदं वक्रं षडङ्गं दशदिशिवसनं दिव्यलिङ्गं नमामि ब्रह्माण्डव्यापदेहावसितयमरुचा भाषमाना भुजङ्गैः कण्ठे कालाकपथा कल्पदर्शिता दण्डकोदण्डहस्ताः रक्षारुद्राक्षमाला प्रकृतिविभवाम्बवामूर्तिवेदाः रुद्र श्रीरुद्रसूक्त प्रकृतिविभवान् प्रयच्छन्दुजौख्यं षट्छमे निजातेभ्यो नमो नमः ईशकरेभ्यो दण्डकृभ्यो नमो नमो मृगयुभ्यश्वनिभ्यो नमो नमः श्वपतिभ्यो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च गण्डाय च नमः कपर्दिने च फलते नमः सहस्राक्षाय च सदनने च नमो गिरिजाय च विविष्टाय च नमो मेढुत्तमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो प्रगते च वर्षीयसे च नमो वृद्धाय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आयवे च जिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च भुग्न्याय च नमः सोभ्याय च परिचर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वराय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च खट्याय च नमः श्रवाय च प्रतिश्रवाय च नमः अजयनाय च अजुरताय च नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो वृक्षाणां पतये नमो नमो तृणे वाणिजाय गजानां पतये नमो नमो उदये वारिवस्कृताय औषधीनां पतये नमो नमो आय जदिगण्डाय च नमः कवर्दिने च प्युक्तकेशाय च नमः सकस्राक्षाय च तदन्वने च नमो गिरिजाय च विविष्टाय च नमो मीडिष्टमाय च सुमने च नमो ह्रस्वाय च नमो वनाय च नमो मृगते च वर्षीयते च नमो वृद्धाय च समृद्ध्वने नमः येत्र्याय च धप्याय च नमो वाच्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवताय च दूरेवताय च नमो हन्त्रे च नीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः नमया गिरिछन्दापसागसीः कामिषं गिरिछन्दगत्ते विवक्षोत्सवे शिवाङ्ग्रत्रदाङ्गुरुमाहुं क्षेपुरुषं जगत् शिवे नवसशाक्त्वा गिरिशाच्चावदामसि यवयं सर्वाः च्वयादुधान्यग असौ यत्ताम्रो अनुरुधो पक्षमङ्गलग केशयमाहुं रुद्रा अभिधो चित्तदा जगत्रजो वै विश्वा भूतानि सत्त्वमृयादिनग नमो अस्तु नीलग्रीवाय जगत्राक्षाय मिरुटे अदो हे अष्टतत्त्वानोऽहं देह्योऽक्रन्नमग प्रबन्धदन्मणत्वमयो रात्रिणियोच्चान्
याच्च देहत्रैरवपराधा भगवो भव अवदत्तनुष्टपुं तगत्राक्षसुदेशे शैत्यल्यानामुखा शिवो नत्सुवना भव विद्यं धनुक्तपत्तिनो विषभ्यो भानवागुंता अने सम्नत्सेडव आमनुष्टदङ्गतिः या देहे धर्मीरुक्तमहत्ते बभूवते धनुः दयात्मान् वित्तवच्चमक्षमया पुरुपूजा नमस्ते यत्वा युद्धायान ददाय दिष्टवे वाप्यामुदते नमो भागभ्यां तव तन्वने परिधे तन्वनो येतिरस्मान् मणन्दवृत्ततः अतोदे त्वारे अस्मिन् ते इदं नमो हिरण्यवागवे सेनान्ये तदाञ्चपतये नमो नो वृक्षेभ्यो अरिकेशेभ्यः पशूनां पतये नमो सत्पिञ्चराय त्रीमदे पदीनां पतये नमो नमो भक्तवर्तिनः ये अन्येषु वर्तन्ते पात्रे विपुमनो जनानि ये वदां पदरिक्षय इनुपदाय भूतः ये दीर्तानि प्रसरन्ति श्रगापुञ्चोनुशङ्करः ये यथावन्तच्च भूयागं तच्च युधो रुद्रावदच्चरे देशागं जगत्रयो धने वदन्वानि विमति नमो रुद्रेभ्यो ये पृथिव्य ये अन्तरिक्षे येषामन्नं वादो वट्टवडपत्तेभ्यो दशप्रासे ददकिनारदप्रतीसे ददोति ददोद्वात्रेभ्यो नमस्ते नोमरेन्ददेनं जट्टो यच्छनो जेट्टिजं भोजं वेददामि त्र्यम्बकं यजामहे सुगन्धिं पुट्टिवर्धनम् ऊर्वार्गं वन्दनात् अग्निच्च महेन्द्रच्च मे सोमच्च महेन्द्रच्च मे सविताच महेन्द्रच्च मे सरस्वती च महेन्द्रच्च मे भूषा च महेन्द्रच्च बृहस्पति च महेन्द्रच्च मे शान्ति शान्तिः हर नमः पार्वती पतये शम्भवे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवदोदशभे नमः नमस्ते गोपते तनुः तयास्मान् विश्वतस्तमैष्मयः परिभुजान् नमस्ते अस्त्वायुधायाः ददाय कृष्णवे द्वाभ्यामुदधे नमो बाहुभ्यां तव तन्वने परिधे तन्वनो येतिरस्मान् वृणक्तविश्वतः अधो येषिदित्तभासेनाः परिणो रुद्रस्य हेतर्वृणक्तिपरिद्वेषु दुर्मतिर्गायोः अवस्थिरामगवद्भ्यस्तनष्टमेट्पस्तोका तनयाय मडय मेढुष्टमसवतम शिवोणत्सुमना भव परमे वृक्ष आयुधं निदायक तिम्मचानाचर विना प्रदागहि विकीर्त विलोकित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोनिमत्पन्निताः सहस्राणि सहस्रदा भागवोस्तवे दासामीशानो भगवः पराचेन मुखाकृते सहस्राणि सहस्रे रुद्रादिभूम्यां तेषागं सहस्रयोजने वदन्मानुम् अस्मिन् महत्यर्णवेः अन्तरिक्षे भवाति नित्यभो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुञ्जसेभ्यो निषादेभ्यश्च भो नमो नमः शुक्रभ्यो धन्वकृभ्यश्च भो चेतसोर्द्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्णो यच्च नो देष्टं नमो जम्बेश्च मे घर्मश्च मे कच्च मे सूर्यश्च मे प्राणश्च मे स्वमे दच्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गलयोश्च मे यज्ञेन कल्पन्ता वृक्ष मे सामच मे स्तोमच्च मे यजुश्च मे दीक्षा च मे तपश्च मे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु तन्वने बाहुभ्यामुदधे नव्याजातवतया नो रुद्रमृडय याते रुद्रशिवा तनूरघोरापापकाशिनी यानस्तनुवाचन्तमया गिरिजन्तापिचाकजीः यामिषुं गिरिछन्दहत्ते विभक्षस्तवे शिवां गिरित्रतां करुमाहिकं धे पुरुषं जगते चोत्तरणाय च नमाचार्याय च लाध्याय च नमश्चट्याय च फेनाय च क्षयणाय च नमक्कवर्धिने च बुलत्याय च नमोगोस्त्याय च कृत्याय च नमत्तल्प्याय च गेक्याय च नमक्काट्याय च कक्वरेष्ठाय च नमो व्याय च रजस्याय च शुक्लयजुर्वेदाय नमः हरिः ओम ओम श्री गणेशाय नमः श्री सरस्वत्यै नमः श्री वेदपुरुषाय नमः श्री गुरुभ्यो नमः अजास्यः पीतवर्णस्यात् यजुर्वेदोक्षसूत्रधेत् वामे कुलिशपाणिस्तो मोतिरमङ्गलप्रदः शारदे वरदे शुभ्रे ललितादिविरन्विते वेदः पुस्तकहस्ताब्जे दिव्याग्रे मम तिष्ठतु हरेः ॐ मायि गृह्णाम्यगरे अग्निगो प्रायसपोखाय सुपराजास्तव यासु वीर्याय मामुदेवताः साचन्ताम् आपां पृष्ठामासीजो निरग्नेः सामुद्रामाभीताः पिन्नवामानम् वर्धमानो महा आचापुक्कारे
दिवो मातराया पारिम्मडा परात्सव ब्रह्माज्ञानं प्राथमं पुरस्ताद्विसी माता सुरोचाप्येन आवाह साबुद्धिन्या उपमा अस्य विष्टाः सातश्चाजो नीमा सातश्च बीवाः हरिः ॐ ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशऋषिभ्यो श्रीनमो गुरुभ्यः श्रीनमो गुरुभ्यः श्रीनमो गुरुभ्यः ॐ नमः सामवेदाय हरिः ॐ नीलोत्पलदलाभासः सामवेदो हयाननः अक्षमालान्वितो दक्षे वामे कुम्भधरस्मृतः सामप्रियं सामगेयं सामवेदसमन्वितं वामदेवमहं वन्दे सामगाश्च महेश्वरान् ॐ नमः सामवेदाय ॐ श्रीगुरुभ्यो नमः हरिः ॐ संगमे च नादायिनाम् इदामिदकम् इदामिदाम् धिया विप्रो जायाता इदामिदकम् इदाहमाइदाङ्गाङ्गां गोस्पादे पुटा ॐ श्री गणेशाय नमः श्री सरस्वते नमः श्री वेदपुरुषाय नमः श्री गुरुभ्यो नमः अथर्वणाविदो वेदो धवलो मनकटानना अक्षमालानितो वामे दक्षे कुम्भधरस्मिता हरि ओम् एत्रि सप्ता पारयन्ति विश्वा रूपाणि विभ्रातः वाचस्पतिर्बलाते सां तन्पो अद्ददातु मे पुनरेहि वाचस्पते देवेन मनसा वसोस्पते निरामय मय्येवास्तु मयि सुतं यैव विवितानुवे आत्मेन इव जया वाचस्पते नियच्युत मय्येवास्तु मयि सुतं हरि ओम् यम यज्ञियम भागमेतुराय स्पोषाय जमानस्य संत ओम अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः ओम अग्निहोत्रादिभक्तपुत्पति पृथिव्यायम् आत्म परिपोषकाय नमः ओम चातुर्वर्ण रक्षकाय नमः ओम लोकरक्षित संकल्पाय नमः ओम ब्रह्मनिष्ठा पराय नमः ओम सर्व पापहराय नमः ओम धर्म रक्षक संतुष्टाय नमः ओम भक्तार्पित जन स्वीकर्त्रे नमः ओम सर्वोपनिषद सारज्ञाय नमः ओम सर्वशास्त्र गम्याय नमः ओम सर्वलोक पितामहाय नमः ओम भक्तापीठ प्रदायकाय नमः ओम ब्रह्मण्य पोषकाय नमः द्वादशलिंग स्थापकाय नमः ओम गान रसज्ञाय नमः श्रवणानंद कर कीर्तये नमः ओम दर्शनानंदाय नमः ओम अद्वैतानंद परिदाय नमः ओम अव्याज करुणामूर्तये नमः
जमाहत्ते